ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वतीदेवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाटाङ्गकीलकस्तोत्रजपे विनियोगः नों नमश्चण्डिकायै मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः श्रेयःप्राप्तिनिमित्ताय नमः सोमार्धतारिणे सर्वमेतद्विजानीयान्मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्यतत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एते न स्तु पतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं ना तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि समग् सिध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रगामास सर्वमेवमिदं शुभं स्तोत्रं वै तच्च गुप्तं चकारसः समाप्नोति न स पुण्येन तां यतावह्नि यन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवन्न संशयः कृष्णायां वा चतुर्दस्यामष्टं यां वा समाहितः ददाति प्रतिगृह्णाति नान्यतैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं योनिष्कीलां विदागेनां नित्यं जपति संस्फुटं ससिद्धस्सगणस्योपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत् न कुर्वाणो विनश्यतिः ततो ज्ञात्वैव सम्पन्नभिदं प्रारभ्यते बुधैः सौभाग्यादिजगत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततश्च प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिपरो मोक्षस्तोगयशेषान किं जनैः इति श्रीभगवत्या कीलकस्तोत्रं सम्पूर्णम् ओम्